सर्वजित्तु। ॐ ज्योतिष्मते च विद्महे कान्तिरूपाय धीमहि तन्नो ज्योतिः प्रचोदयात्। सर्वधारी। ॐ रथारूढाय विद्महे अंशुमते च धीमहि तन्नो विभासः प्रचोदयात्। विरोधी। ॐ ऋषिराजाय विद्महे ब्रह्मपुत्राय धीमहि तन्नः कश्यपः प्रचोदयात्। विकृति। ॐ त्रिशीर्षाय विद्महे षण्मुजाय धीमहि तन्नो रविः प्रचोदयात्। खर। ॐ चतुर्वक्त्राय विद्महे अष्टहस्ताय धीमहि तन्नः सूर्यः प्रचोदयात्। नन्दन। ॐ पञ्चवक्त्राय विद्महे दशभुजाय धीमहि तन्नो भावनुः प्रचोदयात्। विजय। ॐ मृगरूपाय विद्महे षण्मुखाय च धीमहि तन्नः खगः प्रचोदयात्। विजय। ॐ जयप्रदाय विद्महे भुजद्वयाय धीमहि तन्नः पूषः प्रचोदयात्। मन्मथ। ॐ हंसवाहाय विद्महे हिरण्यगर्भाय धीमहि तन्नो देवः प्रचोदयात्। दुर्मुखी। ॐ कपिवाहाय विद्महे विकृतास्याय धीमहि तन्नो मरीचिः प्रचोदयात्।